महागणपतिसहस्रनामस्तोत्रम्। मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान्। शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देवः पूर्वं पुरारातिः पुरत्रयजयोद्यमे। अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणम्। महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायमपृच्छद परिश्रमम्। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयम्। सर्वविघ्नप्रशमनं सर्वकामफलप्रदम्। ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणेश ऋषि महागणपतिर्देवता नानाविधानि छन्दांसि। हुमिति बीजं तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम्। सकलविघ्नविनाशनद्वारा श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। अधकरन्यासः गणेश्वरो गणक्रीड इत्यङ्गुष्ठाभ्यां नमः। कुमारगुरुरीशान इति तर्जनीभ्यां नमः। ब्रह्माण्डकुम्भश्चिद्व्योमेति मध्यमाभ्यां नमः। रक्तो रक्ताम्बरधर इत्यनामिकाभ्यां नमः। सर्वसद्गुरुसंसेव्य इति कनिष्ठिकाभ्यां नमः। लुप्तविघ्नः स्वभक्तानामिति करतलकरपृष्ठाभ्यां नमः। अथाङ्गन्यास छन्दश्छन्दोद्भव इति हृदयाय नमः। निष्कलो निर्मल इति शिरसे स्वाहा। सृष्टिस्थितिलयः क्रीड इति शिखायैव षट्। ज्ञानं विज्ञानमानन्द इति कवचाय हुम्। अष्टाङ्गयोगफलप्रदिति नेत्रत्रयाय वौषट्। अनन्तशक्तिसहित इत्यस्त्राय फट्। भूर्भुवस्वरों इति दिग्बन्धः। अधध्यानं गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम्। बृहदुदरमशेषं भूतिराजं पुराणम्। अमरवरसुपूज्यं रक्तवर्णं सुरेशम्। पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोदामोदः सुरानन्दो मदोत्कटः। हेरम्बः शम्बरशम्भुल्लम्बकर्णो महाबलः। नन्द
भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो यघनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धसिद्धिविनायकः अविघ्नस्तुम्बुरुसिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितोमितः तूष्णोऽङ्गसामसिंहोतितुच्छयोऽधुचयो जयः घोपतप्तगणपतिरभूतानां विश्वकर्ता विश्वमुखो विश्वरूपो निधिकुरः कविः कवेरामशकोकं हन्नो गंहविद्यः ज्येष्ठराजो निधिबतन्निधिप्रियबतप्रियः हिरण्मयपुरान्तस्पस्सोऽयमनुदलमच्छदः कराहतित्थस्पसिन्धुसलिलः पुंशदन्तदि दुमां तु केले कुतुकीन्मपत्तेद उलकावनि कृतिकुन्तैहाणीवनमाले ननवयः वैमुक्षोहतगैकश्यीमादाहति चतुष्यतः सद्यो जातः स्वर्णनुञ्जमेखलेदुन्निनिक्कहृत् बुस्य नो हृत्पसहनो गुणेनारभतिः किटः सुरूपः संवनितादिवासो वीरासलाशयः पीताम्बरः खण्डारदः खण्डले शाखसंस्थितः चित्राङ्गः श्यामदशनो हालचन्दूहविभुजः कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावन् मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्थाम्रफलश्चूतकलिका भृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः रमारमेशपूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराहवामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः संवर्धितमहावृद्धिरुद्धिसिद्धिप्रवर्धनः दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रितां गृहीकृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदत्रवः विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुधारामदो नादो महासंखनिधिप्रियः
नमद्वसुमती माली महापद्मनिधि प्रभुः सर्वसद्गुरु संसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादिसर्वाशावारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावह अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासशोण्डे सौन्दर्यमण्डितः अनन्तानन्तसुखद सुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिताश्रयः कामिनी पालः कामकामिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राण स्वाहा शक्तिः सकीलकः अमृताभिकृता वासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायो नेह्नन्तदृष्टिरप्रमेयो न जरामरः अनाविलो नेः प्रतिहतिरच्युतो नेह्मृतमक्षरः अप्रतर्क्यो यक्षयो यजय्योदनाधारो यनामयो मलः अमेयसिद्धिरद्वैतमघोरोऽयं निसमाननः अनाकारोऽयं धिभूम्यग्निबलग्नोऽयं व्यक्तलक्षणः आधाराधेयवर्जित आखुकेतनाशापूरकाखुमहारथः इक्षुसागरमध्यस्तरिक्षुभक्षणलानसः इक्षुचापातिरेदश्रीरिक्षुचापरसेवितः इन्द्रपोपसमानश्रीरिन्दमीपि समच्युति निन्दीवरबलशावैन्दुवन्दयमण्डितः दिक्तक्तियैराघागलिरापानिन्द्रियातियः इच्छाकरिक्वेत्फंसीकितिपत्करिरुतप्सितः मीशानबोलिनेशालगीशानपिरनग्यः ईशराखयदनपाकरी हामाकरिवर्जितः उतेयौरुहं नौयनुराजलवतीयः उन्नतामिराक्तुं रौडारस्तिमशाप्रलीः मुद्दसालोष्मलमदहूहा बोहदुरासदः रुक्यजुः सामनयनरुद्धिसिद्धिसमर्थकः रोचुचित्तैकसुलभो ऋणत्रयनिमोचिलः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको यजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्व
विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्मशमप्राप्यः शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यशम्बरेश्वरः षड्धारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः साक्षी समुद्रमथनः स्वयं वेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यगः क्षेत्राधिपः क्षमा भर्ता क्षमा क्षमपरायणः क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः लवस्त्रुटिकलाकाष्ठानिमेषस्तत्परक्षणः घटीमुहूर्तप्रहरो दिवानक्तमहर्निशम् पक्षो मासर्त्वयनाब्दयुगं कल्पो महालयः राशिस्तारातिथिव्योगो वारकरणमंशकम् लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्ददकविर्जीवो बुधो भौमः शशिरविः कालसृष्टिः स्थितिर्विश्वं स्थावरं जङ्गमं जगत् भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः त्रिदशापितरः सिद्धा यक्षा रक्षांसि किन्नरः सिद्धविद्याधरा भूता मनुष्यः पशवः खगः समुद्राः सरितशैला भूतं भव्यं भवोद्भवः सांख्यं पातञ्जलं योगं पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं मानुषं पाञ्चरात्रकम् शैवं पाशुपतं कालामुखं भैरवशासतम् शाक्तं वैलायतं सौरं जैजवार्हकसंहितौ सवसत्यप्रमौद्यदितं सुचेतं त्वजीकनम् व्यंहो वोक्षः सुखं होगो यो वस्य किलमर्लहान् स्वस्ति हों वत्सजो स्वाहा षोषट्वशन्तमः यद्वारं दिव्योडमारन्दगोढः संवित्सनुम्ले समः एते काशराधाराय दंशो बरायनः नेकातिभे कवीरये कोरिवे कुस्सरं पथम् भिरुको दिकुदो दिक्षोदिरदो दीपरक्षकः वैवातो नादिनिधनो गन्तरुङ्गो गरातिगः तिघामापिकरश्चेदातिवन्तफलदालकः तिगुरान्तातिरागादिस्त्रिशक्तिशस्तिरोचनः चतुर्दिघवियोगित्तिपरिव्यक्तितमर्तकः चतुर्नाहि शिशपरिकनुडश्चतुरात्मा चतुर्भुजः चतुर्विधो वायमयश्च पुर्वलनः शमाश्रय चपर्खी पूजलुतेगश्चतु ॐ चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधि
अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षणः शतानेकः शतमघः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापः दशसाहस्रफणिभृत्फणी राजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रपाठितः लक्षाधारप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतिकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तो ह्यनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्रह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संवननं विश्वसंवादो वेदपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् उजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपाद्भवेत्तः वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थे सदा सस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षग्रहभयापहम् साम्राज्यसुखदं सर्वसपत्नमदमर्दनम् समस्तकलहध्वंसी दग्धबीजप्ररोहणम् दुःस्वप्नशमनं क्रुद्धस्वामिचित्तप्रसादनं षड्वर्गाष्टमः
सहस्रनामनं प्रोहीरं जतिकं यः सुखोक्ते महागणपतिस्तोत्रं सकामः प्रजपन्नितं यक्षया सकलाङ्घो वानपपक्षेह पार्थिवम् कामरूपः कामधतिः कामदः कामदेश्वरः दुःखायकेत्सितान्धो नमो नमः सुरवरपूजिताङ्घ्रये नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलदयैकसिद्धये नमो नमः करिकलभाननायते इति श्विनिगणरचितचरणः प्रकटितगुरुमितचारुकरणः मदजललहरीकलितकपोलः शमयतु दुरितं गणपतिनाम्ना।